శ్రీ దుర్గా సప్తశతి పదమూడవ అధ్యాయం ॐ श्री दुर्गायै नमः उत्तरचरित्रः सुरथुनकु समाधि वैश्युनकु देवी वरदानमु ध्यानम् ॐ बालार्कमण्डलाभासान् चतुर्बाहुन् त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवीमाहात्म्यमुत् एवं प्रभावा सा देवी यये दन्धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराजा शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य तमृषिं शंसितव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगामसद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुलिन संस्थितः स च वैश्यस्तपस्तेऽपे देवी सूक्तं परञ्जपन् तौ तस्मिन् पुलिने देव्याकृ मूर्तिम् महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ स्तौ बलिञ्चैव निजागात्रा सृगुक्षितम् एवं समाराधयतो स्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षम् प्राहचण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दना मत्तस्तत्प्राप्य तां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमविभ्रं ततो वव्रे नृपो राज्यमविभ्रंशन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि ज्ञानं वव्रे निर्वण्णमानसः ममेत्यहमिति मा प्राज्ञः सङ्गविच्युतिकारकम् देव युवाचा स्वल्पै रहो भिरृपते स्वमराज्यं प्रापस्यते भवान हत्वा रिपुन स्कलितं तव तत्र भविष्यति मृतश्च भूय संप्राप्य जन्म देवाद्विवस्वतः सावर्णिको नाम मनुर्भवान भूवि भविष्यति वैश्यवर्यत्वयायश्च तं प्रयच्छामि संसिध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरल्लब्ध्वा सुरतः क्षत्रियर्षपः सूर्याज्जन्म समासाध्यसावर्णिर्भविता मनुः एवं देव्या वरल्लब्ध्वा सुरतः सूर्याज्जन्मसमासाद्यः सावर्णिर्भविता मनुः क्लीं ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये सुरथवैश्ययोर्वरप्रदानं नामः त्रयोदशः